ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्धां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासं यशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदारां त्वां पद्मिनीमीं शरणं महप्रपद्ये लक्ष्मीर्मेन सतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोधविल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देव सकलकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुक्तिं ददातु मे क्षिप्तिपासामलां ज्येष्ठा लक्ष्मीर्नाशयाम्यहम् अभूतिमसं मृद्दिञ्च सर्वानिर्णुत मे गृहात् गन्धद्वारां दुरादर्शां उच्चपुष्टाष्करीषिणीम् ईश्वरीं सर्वभूतानां तामेहोपहयेस्यम् मनसा काममाकूतिं वाससत्यमसीमहि पशूनागं रूपमन्यस्य मयि श्रीश्रयिताय सह कर्धमेन प्रजाभूता मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निचिदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हृण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां वेकर्णीमिष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो ममावह त्वां मावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूताङ्गा वदास्योस्वान् विन्देय पुरुषानहं यस्य प्रेतो भूत्वा जुहुयादाद्यमन्वहं श्रीपञ्चदशञ्च श्रीकामसतं जपेत् आनन्दकर्दमश्चैव चिक्लीतीति विस्तृताः ऋषयस्ते त्रयपुत्रा स्वयं श्रीदेवी देवताः पद्मासने पद्मौरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अस्वदाय च गोदायि धनदायी महाधने धनं मे दुष्टान् देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हसस्वादिविघवेरधं प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रीमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे धनमग्निर्धनं वायुः धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पति वरं धनमस्तुते वैनतेय सोमंपि पतुर्तः सोमं धनस्य सोमिनो महेन्द्रदाद सोमनि न क्रोधो न समास्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेस्तदा वर्षन्तु ते भावृदिवो अभ्रसविजितः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजः पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मयसन्दस्याः मयि सन्निधस्त्वा या सा पद्मासनस्था विपुलकर्तटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिः स्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीदिव्ये गजेन्द्रे मणिगणकस्तैः स्थापिता हेमकुम्भैः
नित्यं सा पद्महस्ता मम वस्तुगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीक्षेरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षविभवद्ब्रह्मेन्द्रगङ्गाधरं त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च सुप्रसन्ना मम सर्वदा पराङ्कुशोपासमभीतमुद्रां करैर्वहन्ती कमलासनस्थां बालार्ककोटिप्रतिभान्तनेत्रां भजेऽहं वां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते सरसजनलये सरोजहस्ते धौळतरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिगिरिप्रसीद मह्यम् ॐ विष्णुपत्नीं क्षमादेवीं माधवी माधवप्रियां विष्णुप्रियसखीं देवी नमाम्यच्युतवल्लभां श्रीमहालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्यामायुष्यमारोग्यमाविधात् पवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदार्ढ्यपापक्षुद्राप मृत्यवः भयशोकमनस्ताप नश्यन्तु मम सर्वदा श्रिये जातश्रिया अनिर्याय श्रियं वयोजरितृभ्यो ददातु श्रियं वसाना अमृततत्त्वा मायन् भजन्ति सद्यः सविता विदद्यान् श्रिय एवैनं तच्छ्रिया माददाति संततमृच्छा वशकृतं कृत्यं संधतं सन्धीयते प्रजया पशुभिः एयं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।